ॐ जातवेदसे सुनवाम सोम मराति यतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देविगुं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षी अग्ने अत्रि वन्मनसा गृणानो अस्माकं बोध्यविता तनुना प्रतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सदस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु सना च होता नव्यश्च सत्सी स्वाञ्चा आग्ने तनुवं पिप्र यस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्ट मयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोक इह मादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः